श्रीवासुदेवो नरनारायण प्रभुः भक्तिधर्मात्मजो जन्म कृष्णो नारायणो हरि हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दन बृहद्व्रतकर शुद्धो राधाकृष्णेष्टदैवता मरुत्सुतप्रियः काली भैरवाद्यतिभीषणः जितेन्द्रियोदिताहारस् तीव्रवैराग्य आस्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृत्यैर्थिकार्जित क्षमानिधि सदो निद्रो ध्याननिष्ठस्तपः प्रियः सिद्धेश्वर स्वतन्त्रश्च ब्रह्मविद्याप्रवर्तकः पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्तिर्निर्दोषो सुरगुरुर्वादिमोहनः अधिकारुण्यनयन उद्धवाद्वप्रवर्तकः महाव्रतः साधुशील साधुविप्रपूजकः अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायण स्वामी कालदोषनिवारकः सच्छास्त्रभ्यसनः सद्य समाधिस्थितिकारकः कृष्णार्थस्थापनकरः कौलद्विट्कलितारकः प्रकाशरूपो निर्दम्ब सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिर्ब्रह्मधाम दर्शकश्चापराजितः आसमुद्रान्त सत्कीर्ति शितसंस्कृतिमोचनः उदारः सजानन्द साध्वी धर्मप्रवर्तकः कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः पञ्चायतन सन्मानो नैष्ठिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्य प्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडूर्मी विजयक्षमः निरहङ्कृति अद्रोह ऋजु सर्वोपकारकः नियामकश्चोपशम स्थितिर्विनयवान् गुरुः अजातवैरी निर्लोभो महापुरुष आत्मदः अखण्डिताशमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्तिघ्नो यमदूतविमोचकः पूर्णकामः सत्यवादी गुणग्राही गतस्मयः सदाचारप्रियतरः पुण्यश्रवणकीर्तनः सर्वमङ्गलसद्रूप नानागुणविचेष्टितः सर्वमङ्गलसद्रूप नानागुणविचेष्टितः।